మహాలక్ష్మి అష్టకం నమస్తే స్తో మహామాయ श्रीपीठे सुरपूजिते शङ्खचक्रागदाहस्ते महालक्ष्मी नमोस्तु ते नमस्ते गरुडारूढे डोला सुरभयङ्करी सर्वपापा हरे देवी महालक्ष्मी नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टा भयङ्करी सर्वदुःखा हरे देवी महालक्ष्मी नमोऽस्तु ते सिद्धि ुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते आद्यन्तरहिते देवी आदिशक्ति महेश्वरी योगज्ञे योगसम्भूते महालक्ष्मी नमोऽस्तु ते स्थूलसूक्ष्मा महारौद्रे महोधरे महो महापापा हरे देवी महालक्ष्मी नमोऽस्तु ते पद्मासनस्थिते देवी परब्रह्मास्वरूपिणी परमेशी जगन्माता महालक्ष्मी नमोऽस्तु ते देवी नानालङ्कारभूषिते जयस्थिते जगन्मातः महालक्ष्मीनमोऽस्तु ते महालक्ष्मष्टकं स्तोत्रं यः पठेत् भक्तिमान्नरः सर्वसिद्धिमवाप्नोति राजां प्राप्नोति सर्वदा एककाले पठेन् नित्यं महापापविनाशनम् द्विकालं यः धनधान्या धनधान्यसमन्वितं त्रिकालं यः पटेन्नित्यं महाशत्रुविनाशनं प्रसन्ना वरदा सुभा